अथ श्रीदेवी अथवा पार्वती सहस्रनाम स्तोत्रम्। अथ देवी माहात्म्यम् द्वादशोऽध्यायः। सूत उवाच इत्याकर्ण्याथ मुनयः कूर्मरूपेण भाषितम् विष्णुना पुनरेवैनं पप्रच्छुः प्रणता हरिम्। ऋषय ऊचुः कैषा भगवती देवी शङ्करार्धशरीरिणी शिवा सती हैमवती यथावद्ब्रूहि पृच्छताम्। तेषां तद्वचनं श्रुत्वा मुनीनां पुरुषोत्तमः प्रत्युवाच महायोगी ध्यात्वा स्वं परमं पदम्। श्रीकूर्म उवाच पुरा पितामहेनोक्तं मेरुपृष्ठे सुशोभने रहस्यमेतद्विज्ञानं गोपनीयं विशेषतः। सांख्यानां परमं सांख्यं ब्रह्मविज्ञानमुत्तमं संसारार्णवमग्नानां जन्तूनामेकमोचनम्। या सा माहेश्वरी शक्तिर्ज्ञानरूपातिलालसा व्योमसंज्ञा पराकाष्ठा सेयं हैमवती मता। शिवा सर्वगतानन्ता गुणातीतातिनिष्कला एकानेकविभागस्था ज्ञानरूपातिलालसा। अनन्या निष्कले तत्त्वे संस्थिता तस्य तेजसा स्वाभाविकी च तन्मूला प्रभा भानोरिवामला। एका माहेश्वरी शक्तिरनेकोपाधियोगतः परावरेण रूपेण क्रीडते तस्य सन्निधौ। सेयं करोति सकलं तस्याः कार्यमिदं जगत् न कार्यं नापि करणमीश्वरस्येति सूरयः। चतस्रः शक्तयो देव्याः स्वरूपत्वेन संस्थिताः अधिष्ठानवशात्तस्याः शृणुध्वं मुनिपुङ्गवाः। शान्तिर्विद्या प्रतिष्ठा च निवृत्तिश्चेति ताः स्मृताः चतुर्व्यूहस्ततो देवः प्रोच्यते परमेश्वरः। अनया परया देवः स्वात्मानन्दं समश्नुते चतुर्ष्वपि च वेदेषु चतुर्वृत्तिर्महेश्वरः। अस्यास्त्वनादिसंसिद्धमैश्वर्यमतुलं महत् तत्सम्बन्धादनन्तैषा रुद्रेण परमात्मना। सैषा सर्वेश्वरी देवी सर्वभूतप्रवर्तिका प्रोच्यते भगवान् कालो हरिः प्राणो महेश्वरः। तत्र सर्वमिदं प्रोतमोतं चैवाखिलं जगत् स कालाग्निर्हरो देवो गीयते वेदवादिभिः। कालः सृजति भूतानि
कालः संहरते प्रजाः सर्वे कालस्य वशगा न कालः कस्यचिद्वशः प्रधानं पुरुषस्तत्त्वं महानात्मा त्वहङ्कृतिः कालेनान्यानि तत्त्वानि समाविष्टानि योगिना तस्य सर्वजगन्मूर्तिः शक्तिर्मायेति विश्रुता तयेयं भ्रामयेदीशो मायावी पुरुषोत्तमः सैषा मायात्मिका शक्तिः सर्वाकारा सनातनी विश्वरूपं महेशस्य सर्वदा संप्रकाशयेत् अन्याश्च शक्तयो मुख्यास्तस्य देवस्य निर्मिताः ज्ञानशक्तिः क्रियाशक्तिः प्राणशक्तिरिति त्रयम् सर्वासामेव शक्तीनां शक्तिमन्तो विनिर्मिताः माययैवाथ विप्रेन्द्राः सा चानादिरनीश्वरा सर्वशक्त्यात्मिका माया दुर्निवारा दुरत्यया मायावी सर्वशक्तिशः कालः कालकरः प्रभुः करोति कालः सकलं संहरेत् काल एव हि कालः स्थापयते विश्वं कालाधीनमिदं जगत् लब्ध्वा देवाधिदेवस्य सन्निधिं परमेष्ठिनः अनन्तस्याखिलेशस्य शम्भोः कालात्मनः प्रभोः प्रधानं पुरुषो माया मायी चैवं प्रभिद्यते एका सर्वगतानन्ता केवला निष्कला शिवा एका शक्तिः शिवैकोऽपि शक्तिमानुच्यते शिवः शक्तयः शक्तिमन्तोऽन्ये सर्वशक्तिसमुद्भवाः शक्तिशक्तिमतोर्भेदं वदन्ति परमार्थतः अभेदं चानुपश्यन्ति योगिनस्तत्त्वचिन्तकाः शक्तयो गिरिजा देवी शक्तिमानथ शङ्करः विशेषः कथ्यते चायं पुराणे ब्रह्मवादिभिः भोग्या विश्वेश्वरी देवी महेश्वरपतिव्रता प्रोच्यते भगवान् भोक्ता कपर्दी नीललोहितः मन्ता विश्वेश्वरो देवः शङ्करो मन्मथान्तकः प्रोच्यते सद्भिरीशानी मन्तव्या च विचारतः इत्येतदखिलं विप्राः शक्तिमदुद्भवम् प्रोच्यते सर्ववेदेषु मुनिभिस्तत्त्वदर्शिभिः एतत् प्रदर्शितं दिव्यं देव्या माहात्म्यमुत्तमम् सर्ववेदान्तवादेषु निश्चितं ब्रह्मवादिभिः एकं सर्वगतं सूक्ष्मं कूटस्थमचलं ध्रुवं
योगिनस्तत्प्रपश्यन्ति महादेव्याः परं पदम् आनन्दमक्षरं ब्रह्म केवलं निष्कलं परं योगिनस्तत्प्रपश्यन्ति महादेव्याः परं पदम् परात्परतरं तत्त्वं शाश्वतं शिवमच्युतम् अनन्तप्रकृतौ लीनं देव्यास्तत्परमं पदम् शुभं निरञ्जनं शुद्धं निर्गुणं द्वैतवर्जितम् आत्मोपलब्धिविषयं देव्यास्तत्परमं पदम् सैषा धात्री विधात्री च परमानन्दमिच्छताम् संसारतापानखिलान् निहन्तेश्वर संश्रयात् तस्माद्विमुक्तिमन्विच्छन् पार्वतीं परमेश्वरीम् आश्रयेत् सर्वभूतानामात्मभूतां शिवात्मिकाम् लब्ध्वा च पुत्रीं सर्वाणीं तपस्तप्त्वा सुदुश्चरं सभार्यः शरणं यातः पार्वतीं परमेश्वरीम् तां दृष्ट्वा जायमानां च स्वेच्छयैव वराननां मेनाहिमवतः पत्नी प्राहेदं पर्वतेश्वरम् मेनोवाच पश्य बालामिमां राजन् राजीवसदृशाननां हिताय सर्वभूतानां जाता च तपसा वयोः सोऽपि दृष्ट्वा ततः देवीं तरुणादित्यसन्निभां कपर्दिनीं चतुर्वक्त्रां त्रिनेत्रामतिलालसाम् अष्टहस्तां विशालाक्षीं चन्द्रावयवभूषणां निर्गुणां सगुणां साक्षात् सदसद्व्यक्तिवर्जिताम् प्रणम्य शिरसा भूमौ तेजसा चातिव्यूहलः भीतः कृताञ्जलिस्तस्याः प्रोवाच परमेश्वरीम् हिमवान उवाच का त्वं देवि विशालाक्षी शशाङ्कावयवाङ्किते न जाने त्वामहं वत्से यथावद्ब्रूहि पृच्छते गिरीन्द्रवचनं श्रुत्वा ततः सा परमेश्वरी व्याजहार महाशैलं योगिनामभयप्रदा देव्युवाच मां विद्धि परमां शक्तिं महेश्वरसमाश्रयाम् अनन्यामव्ययामेकां यां पश्यन्ति मुमुक्षवः अहं वै सर्वभावानामात्मा सर्वात्मना शिवा शाश्वतैश्वर्यविज्ञानमूर्तिः सर्वप्रवर्तिका अनन्तानन्तमहिमा संसारार्णवतारिणी दिव्यं ददामि ते चक्षुः पश्य मे रूपमैश्वरम् एतावदुक्त्वा विज्ञानं दत्त्वा हिमवते स्वयं
स्वं रूपं दर्शयामास दिव्यं तत्पारमेश्वरम् कोटिसूर्यप्रतीकाशं तेजोबिम्बं निराकुलं ज्वालामालासहस्राढ्यं कालानलशतोपमम् दंष्ट्राकरालं दुर्धर्षं जटामण्डलमण्डितं त्रिशूलबरहस्तं च घोररूपं भयानकम् प्रशान्तं सौम्यवदनमनन्ताश्चर्य संयुतं चन्द्रावयवलक्ष्माणं चन्द्रकोटिसमप्रभम् किरीटिनं गदाहस्तं नूपुरैरुपशोभितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् शङ्खचक्रधरं काम्यं त्रिनेत्रं कृत्तिवाससम् अण्डस्थं चाण्डबाह्यस्थं बाह्यमाभ्यन्तरं परम् सर्वशक्तिमयं शुभ्रं सर्वाकारं सनातनं ब्रह्मेन्द्रोपेन्द्रयोगीन्द्रैर्वन्द्यमानपदाम्बुजम् सर्वतः पाणिपादान्तं सर्वतोक्षिशिरोमुखं सर्वमावृत्य तिष्ठन्तीं ददर्श परमेश्वरीम् दृष्ट्वा तदीदृशं रूपं देव्या माहेश्वरं परं भयेन च समाविष्टः स राजा हृष्टमानसः आत्मन्याधाय चात्मानमोङ्कारं समनुस्मरन् नाम्नामष्टसहस्रेण तुष्टाव परमेश्वरीम् हिमवान उवाच शिवो मा परमाशक्तिरनन्ता निष्कलामला शान्ता माहेश्वरी नित्या शाश्वती परमाक्षरा अचिन्त्या केवलानन्त्या शिवात्मा परमात्मिका अनादिरव्यया शुद्धा देवात्मा सर्वगाचला एकानेकविभागस्था मायातीता सुनिर्मला महामाहेश्वरी सत्या महादेवी निरञ्जना काष्ठा सर्वान्तरस्था च चिच्छक्तिरतिलालसा नन्दा सर्वात्मिका विद्या ज्योतिरूपामृताक्षरा शान्तिः प्रतिष्ठा सर्वेषां निवृत्तिरमृतप्रदा व्योममूर्तिर्व्योमलया व्योमाधाराच्युतामरा अनादिनिधनामोघा कारणात्मा कलाकुला स्वतः प्रथमजानाभिरमृतस्यात्मसंश्रया प्राणेश्वरप्रिया माता महामहिषघातिनी प्राणेश्वरी प्राणरूपा प्रधानपुरुषेश्वरी सर्वशक्तिः कलाकारा ज्योत्स्नेन्दोर्महिमास्पदा सर्वकार्यनियन्त्री च
सर्वभूतेश्वरेश्वरी संसारयोनिः सकला सर्वशक्तिसमुद्भवा संसारपोता दुर्वारा दुर्निरीक्ष्या दुरासदा प्राणशक्तिः प्राणविद्या योगिनी परमा कला महाविभूतिर्दुर्धर्षा मूलप्रकृतिसम्भवा अनाद्यनन्तविभवा परमाद्यापकर्षिणी सर्गस्थित्यन्तकरणी सुदुर्वाच्या दुरत्यया शब्दयोनिः शब्दमयी नादाख्या नादविग्रहा अनादिरव्यक्तगुणा महानन्दा सनातनी आकाशयोनिर्योगस्था महायोगेश्वरेश्वरी महामाया सुदुष्पारा मूलप्रकृतिरीश्वरी प्रधानपुरुषातीता प्रधानपुरुषात्मिका पुराणा चिन्मयी पुंसामादिपुरुषरूपिणी भूतान्तरस्था कूटस्था महापुरुषसंज्ञिता जन्ममृत्युजरातीता सर्वशक्तिसमन्विता व्यापिनी चानवच्छिन्ना प्रधानानुप्रवेशिनी क्षेत्रज्ञशक्तिरव्यक्तलक्षणा मलवर्जिता अनादिमाया संभिन्ना त्रितत्वा प्रकृतिग्रहा महामाया समुत्पन्ना तामसी पौरुषे ध्रुवा व्यक्ताव्यक्तात्मिका कृष्णा रक्ता शुक्ला प्रसूतिका अकार्या कार्यजननी नित्यं प्रसवधर्मिणी सर्गप्रलयनिर्मुक्ता सृष्टिस्थित्यन्तधर्मिणी ब्रह्मगर्भा चतुर्विंशा पद्मनाभाच्युतात्मिका वैद्युती शाश्वती योनिर्जगन्मातेश्वरप्रिया सर्वाधारा महारूपा सर्वैश्वर्यसमन्विता विश्वरूपा महागर्भा विश्वेशेच्छानुवर्तिनी महीयसी ब्रह्मयोनिर्महालक्ष्मी समुद्भवा महाभिमानमध्यस्था महानिद्रात्महेतुका सर्वसाधारिणी सूक्ष्मा यविद्या पारमार्थिका अनन्तरूपानन्तस्था देवी पुरुषमोहिनी अनेकाकारसंस्थाना कालत्रयविवर्जिता ब्रह्मजन्मा हरेर्मूर्तिर्ब्रह्म विष्णु शिवात्मिका ब्रह्मेश विष्णुजननी ब्रह्माख्या ब्रह्म संश्रया व्यक्ता प्रथमजा ब्राह्मी महती ब्रह्मरूपिणी वैराग्यैश्वर्यधर्मात्मा ब्रह्ममूर्तिर्हृदि स्थिता अपां योनिः स्वयंभूतिर्मानसी तत्त्वसंभवा ईश्वराणि च सर्वाणि शंकरार्धशरीरिणी
भवानी चैव रुद्राणी महालक्ष्मीरथाम्बिका महेश्वरसमुत्पन्ना भुक्तिमुक्तिफलप्रदा सर्वेश्वरी सर्ववन्द्या नित्यं मुदितमानसा ब्रह्मेन्द्रोपेन्द्रनमिता शङ्करेच्छानुवर्तिनी ईश्वरार्धासनगता महेश्वरपतिव्रता सकृद्विभाता सर्वार्तिसमुद्र परिशोषिणी पार्वती हिमवत्पुत्री परमानन्ददायिनी गुणाढ्या योगजा योग्या ज्ञानमूर्तिर्विकासिनी सावित्री कमला लक्ष्मी श्रीरनन्तोरसि स्थिता सरोजनिलया गंगा योगनिद्रासुरार्दिनी सरस्वती सर्वविद्या जगज्येष्ठा सुमंगला वाग्देवी वरदा वाच्या कीर्तिः सर्वार्थसाधिका योगीश्वरी ब्रह्मविद्या महाविद्या सुशोभना गुह्यविद्यात्मविद्या च धर्मविद्यात्मभाविता स्वाहा विश्वंभरा सिद्धिः स्वधा मेधा धृतिः श्रुतिः नीतिः सुनीतिः सुकृतिर्माधवी नरवाहिणी पूज्या विभावती सौम्या भोगिनी भोगशायिनी शोभावशंकरी लोला मालिनी परमेष्ठिनी त्रैलोक्यसुंदरी रम्या सुंदरी कामचारिणी महानुभावा सत्वस्था महामहिषमर्दनी पद्ममाला पापहरा विचित्रमुकुटांगदा कांता चित्रांबरधरा दिव्याभरणभूषिता हंसाख्या व्योमनिलया जगत्सृष्टिविवर्धिनी नियंत्रा यंत्रमध्यस्था नंदिनी भद्रकालिका आदित्यवर्णा कौमारी मयूरवरवाहना वृषासनगता गौरी महाकाली सुरार्चिता अदितिर्नियता रौद्रे पद्मगर्भा विवाहना विरूपाक्षी लेलिहाना महासुरनिवासिनी महाफलानवद्यांगी कामरूपा विभावरी विचित्ररत्नमुकुटा प्रणतार्तिप्रभञ्जनी कौशिकी कर्षणी रात्रिस्त्रिदशार्ति विनाशिनी बहुरूपा सुरूपा च विरूपा रूपवर्जिता भक्तार्तिशमनी भव्या भवतापविनाशनी निर्गुणा नित्यविभवा निस्सारा निरपत्रपा तपस्विनी सामगीतिर्भवांगनिलयालया
दीक्षा विद्याधरी दीप्ता महेन्द्रारिनिपातिनी सर्वातिशायिनी विद्या सर्वसिद्धिप्रदायिनी सर्वेश्वरप्रिया तार्क्षी समुद्रान्तरवासिनी अकलंका निराधारा नित्यसिद्धा निरामया कामधेनुर्बृहद्गर्भा धीमती मोहनाशिनी निस्संकल्पा निरातंका विनया विनयप्रदा ज्वालामाला सहस्राढ्या देवदेवी मनोमयी महाभगवती भर्गा वासुदेव समुद्भवा महेन्द्रोपेन्द्र भगिनी भक्तिगम्या परावरा ज्ञानज्ञेया जरातीता वेदांत विषया गतिः दक्षिणा दहना दान्ता सर्वभूत नमस्कृता योगमाया विभावज्ञा महामोहा गरीयसी संध्या सर्वसमुद्भूतिर्ब्रह्म विद्याश्रयादिभिः बीजाङ्कुरसमुद्भूतिर्महाशक्तिर्महामतिः क्षान्तिः प्रज्ञा चितिः संविन्महाभोगीन्द्रशायिनी विकृतिः शाङ्करी शान्तिर्गणगन्धर्वसेविता वैश्वानरी महाशाला देवसेना गुहप्रिया महारात्रिः शिवानन्दा शची दुःस्वप्ननाशिनी इज्या पूज्या जगद्धात्री दुर्विनेया स्वरूपिणी गुहाम्बिका गुणोत्पत्तिर्महापीठा मरुत्सुता हव्यवाहान्तरागादिर्हव्यवाह समुद्भवा जगद्योनिर्जगन्माता जन्म मृत्युजरातिगा बुद्धिर्महाबुद्धिमती पुरुषान्तरवासिनी तरस्विनी समाधिस्था त्रिनेत्रा दिवि संस्थिता सर्वेन्द्रियमनोमाता सर्वभूत हृदि स्थिता संसारतारिणी विद्या ब्रह्मवादिमनोलया ब्रह्माणि बृहती ब्राह्मी ब्रह्मभूता भवारणी हिरण्मयी महारात्रिः संसारपरिवर्तिका सुमालिनी सुरूपा च भाविनी हारिणी प्रभा उन्मीलनी सर्वसः सर्वप्रत्ययसाक्षिणी सुसौम्या चन्द्रवदना ताण्डवासक्तमानसा सत्त्वशुद्धिकरी शुद्धिर्मलत्रयविनाशिनी जगत्प्रिया जगन्मूर्तिस्त्रिमूर्तिरमृताश्रया निराश्रया निराहारा निरङ्कुशपदोद्भवा चक्रहस्ता विचित्रांगी शृग्विणी पद्मधारिणी परावरविधानज्ञा महापुरुषपूर्वजा
विद्येश्वर प्रिया विद्युज्जिह्वाजितश्रमा विद्यामयी सहस्राक्षी सहस्रवदनात्मजा सहस्ररश्मिः सत्वस्था महेश्वरपदाश्रया क्षालिनी मृण्मयी व्याप्ता तैजसे पद्मबोधिका महामायाश्रया मान्या महादेव मनोरमा व्योमलक्ष्मीः सिंहरथा चेकितानामितप्रभा वीरेश्वरी विमानस्था विशोकाशोकनाशिनी अनाहता कुण्डलिनी नलिनी पद्मभासिनी सदानन्दा सदा कीर्तिः सर्वभूताश्रयस्थिता वाग्देवता ब्रह्मकला कलातीता कलारणी ब्रह्मश्रीर्ब्रह्महृदया ब्रह्मविष्णुशिवाग्रजा व्योमशक्तिः क्रियाशक्तिर्ज्ञानशक्तिः परागतिः क्षोभिका बन्धिका भेद्या भेदाभेदविवर्जिता अभिन्ना भिन्नसंस्थाना वशिनी वंशहारिणी गुह्यशक्तिर्गुणातीता सर्वदा सर्वतोमुखी भगिनी भगवत्पत्नी सकला कालकारिणी सर्ववित् सर्वतो भद्रा गुह्यातीता गुहारणी प्रक्रिया योगमाता च गंगा विश्वेश्वरेश्वरी कपिला कापिला कांता कमलाभा कलांतरा पुण्या पुष्करिणी भोक्त्री पुरंदर पुरस्सरा पोषणी परमैश्वर्य भूतिदा भूतिभूषणा पंचब्रह्म समुत्पत्तिः परमार्थार्थ विग्रहा धर्मोदया भानुमती योगिज्ञेया मनोजवा मनोरमा मनोरस्का तापसी वेदरूपिणी वेदशक्तिर्वेदमाता वेदविद्या प्रकाशिनी योगेश्वरेश्वरी माता महाशक्तिर्मनोमयी विश्वावस्थाभियन्मूर्तिर्विद्युन्माला विहायसी किन्नरी सुरभिर्विद्या नंदिनी नंदिवल्लभा भारती परमानंदा परापर विभेदिका सर्वप्रहरणोपेता काम्या कामेश्वरेश्वरी अचिन्त्यानंत विभवा हृल्लेखा कनकप्रभा कूष्माण्डे धनरत्नाढ्या सुगंधा गंधदायिनी त्रिविक्रमपदोद्भूता धनुष्पाणिः शिवोदया सुदुर्लभा धनाध्यक्षा धन्या पिंगललोचना शांतिः प्रभावती दीप्तिः पंकजायतलोचना आद्या
हृत्कमलोद्भूता गवां माता रणप्रिया सत्क्रिया गिरिशा शुद्धिर्नित्यपुष्टा निरन्तरा दुर्गा कात्यायनी चण्डी चर्चितांगा सुविग्रहा हिरण्यवर्णा जगति जगद्यन्त्रप्रवर्तिका मन्दराद्रिनिवासा च शारदा स्वर्णमालिनी रत्नमाला रत्नगर्भा पुष्टिर्विश्वप्रमाथिनी पद्मानना पद्मनिभा नित्यतुष्टामृतोद्भवा धुन्वती दुष्प्रकम्पा च सूर्यमाता दृशद्वती महेन्द्रभगिनी सौम्या वरेण्या वरदायिका कल्याणी कमलावासा पंचचूड़ा वरप्रदा वाच्यामरेश्वरी वन्द्या दुर्जया दुरतिक्रमा कालरात्रिर्महावेगा वीरभद्रप्रिया हिता भद्रकाली जगन्माता भक्तानां भद्रदायिनी कराला पिंगलाकारा कामभेदा महास्वना यशस्विनी यशोदा च षडध्व परिवर्तिका शंखिनी पद्मिनी सांख्या सांख्ययोग प्रवर्तिका चैत्रा संवत्सरारूढ़ा जगत्संपूर्णीन्द्रजा शुंभारि खेचरी स्वस्था कंबुग्रीवा कलिप्रिया खगध्वजा खगारूढ़ा वाराही पूगमालिनी ऐश्वर्य पद्मनिलया विरक्ता गरुडासना जयन्ती हृद्गुहागम्या शंकरेष्टगणाग्रणीः संकल्पसिद्धा साम्यस्था सर्वविज्ञानदायिनी कलिः कल्कविहन्त्री च गुह्योपनिषदुत्तमा निष्ठा दृष्टिः स्मृतिर्व्याप्तिः पुष्टिस्तुष्टिः क्रियावती विश्वामरेश्वरेशाना भुक्तिर्मुक्तिः शिवामृता लोहिता सर्पमाला च भीषणी नरमालिनी अनन्तशयनानन्ता नरनारायणोद्भवा नृसिंही दैत्यमथनी शंखचक्रगदाधरा संकर्षणसमुत्पत्तिरम्बिका पादसंश्रया महाज्वाला महामूर्तिः सुमूर्तिः सर्वकामधुक् सुप्रभा सुस्तना गौरी धर्मकामार्थमोक्षदा भ्रूमध्यनिलया पूर्वा पुराणपुरुषारणिः महाविभूतिदा मध्या सरोजनयना समा अष्टादशभुजा नाद्या नीलोत्पलदलप्रभा सर्वशक्त्यासनारूढ़ा धर्मा धर्म विवर्जिता
वैराग्यज्ञाननिरता निरालोका निरिन्द्रिया विचित्रगहना धारा शाश्वतस्थानवासिनी स्थानेश्वरी निरानन्दा त्रिशूलवरधारिणी अशेषदेवता मूर्तिर्देवता वरदेवता गणाम्बिका गिरेः पुत्री निशुम्भविनिपातिनी अवर्णा वर्णरहिता त्रिवर्णा बीजसंभवा अनन्तवर्णानन्यस्था शङ्करी शान्तमानसा अगोत्रा गोमती गोप्त्री गुह्यरूपा गुणोत्तरा गौर्गीर्गव्यप्रिया गौणी गणेश्वर नमस्कृता सत्यभामा सत्यसन्धा त्रिसन्ध्या सन्धिवर्जिता सर्ववादाश्रया संख्या सांख्ययोगसमुद्भवा असंख्येया प्रमेयाख्या शून्या शुद्धकुलोद्भवा विन्दुनादसमुत्पत्तिः शम्भुवामा शशिप्रभा पिशङ्गाभेदरहिता मनोज्ञा मधुसूदनी महाश्रीः श्रीसमुत्पत्तिस्तमः पारे प्रतिष्ठिता त्रितत्त्वमाता त्रिविधा सुसूक्ष्मपदसंश्रया शान्त्यतीता मलातीता निर्विकारा निराश्रया शिवाख्या चित्तनिलया शिवज्ञानस्वरूपिणी दैत्यदानवनिर्मथनी काश्यपी कालकर्णिका शास्त्रयोनिः क्रियामूर्तिश्चतुर्वर्गप्रदर्शिका नारायणी नरोद्भूतिः कौमुदी लिङ्गधारिणी कामुकी ललिता भावा परावरविभूतिदा परार्धजातमहिमा वडवा वामलोचना सुभद्रा देवकी सीता वेदवेदाङ्गपारगा मनस्विनी मन्युमाता महामन्युसमुद्भवा अमन्युरमृता स्वादा पुरुहूता पुरुष्टुता अशोच्या भिन्नविषया हिरण्यरजतप्रिया हिरण्या राजती हैमी हेमाभरणभूषिता बिभ्राजमाना दुर्ज्ञेया ज्योतिष्टोमफलप्रदा महानिद्रा समुद्भूतिरनिद्रा सत्यदेवता दीर्घा ककुद्मिनी हृद्या शान्तिदा शान्तिवर्धिनी लक्ष्म्यादिशक्तिजननी शक्तिचक्रप्रवर्तिका त्रिशक्तिजननी जन्या षडूर्मि परिवर्जिता सुधामा कर्मकरणी युगान्तदहनात्मिका संकर्षणी जगद्धात्री कामयोनिः किरीटिनी ऐन्द्री त्रैलोक्यनमिता
वैष्णवी परमेश्वरी प्रद्युम्नदयिता दान्ता युग्मदृष्टिस्त्रिलोचना मदोत्कटा हंसगतिः प्रचण्डा चण्डविक्रमा वृषावेशा वियन्मात्रा विन्ध्यपर्वतवासिनी हिमवन्मेरुनिलया कैलासगिरिवासिनी चाणूरहन्त्रितनया नीतिज्ञा कामरूपिणी वेदवेद्या व्रतस्नाता ब्रह्मशैलनिवासिनी वीरभद्रप्रजा वीरा महाकाम समुद्भवा विद्याधरप्रिया सिद्धा विद्याधरनिराकृतिः आप्यायनी हरन्ती च पावनी पोषणी कला मातृका मन्मथोद्भूता वारिजा वाहनप्रिया करीषिणी सुधावाणी वीणावादनतत्परा सेविता सेविका सेव्या सिनीवाली गरुत्मते अरुन्धती हिरण्याक्षी मृगाक्षी मानदायिनी वसुप्रदा वसुमती बसोर्धारा वसुन्धरा धारा धरावरारोहा चराचरसहस्रदा श्रीफला श्रीमती श्रीशा श्रीनिवासा शिवप्रिया श्रीधरा श्रीकरी कल्या श्रीधरार्धशरीरिणी अनन्तदृष्टिरक्षुद्रा धात्रीशा धनदप्रिया निहन्त्री दैत्यसङ्घानां सिंहिका सिंहवाहना सुवर्चला च शुश्रोणी सुकीर्तिश्छिन्नसंशया रसज्ञा रसदा रामा लेलिहानामृतश्रवा नित्योदिता स्वयं ज्योतिरुत्सुकामृतजीवनी वज्रतुण्डा वज्रजिह्वा वैदेही वज्रविग्रहा मङ्गल्या मङ्गला माला निर्मला मलहारिणी गान्धर्वी गारुडी चान्द्री कम्बलाश्वतरप्रिया सौदामिनी जनानन्दा भ्रुकुटी कुटिलानना कर्णिकारकराकक्ष्या कंसप्राणापहारिणी युगन्धरा युगावर्ता त्रिसन्ध्या हर्षवर्धिनी प्रत्यक्षदेवता दिव्या दिव्यगन्धाधिवासना शक्रासनगता शाक्री साध्या चारुशरासना इष्टा विशिष्टा शिष्टेष्टा शिष्टा शिष्टप्रपूजिता शतरूपा शतावर्ता विनता सुरभिः सुरा सुरेन्द्रमाता सुद्युम्ना सुषुम्ना सूर्यसंस्थिता समीक्षा सत्प्रतिष्ठा च निवृत्तिर्ज्ञानपारगा धर्मशास्त्रार्थकुशला धर्मज्ञा धर्मवाहना धर्माधर्मविनिर्मात्री
धार्मिकाणां शिवप्रदा धर्मशक्तिर्धर्ममयी विधर्मा विश्वधर्मिणी धर्मान्तरा धर्ममयी धर्मपूर्वा धनावहा धर्मोपदेष्ट्री धर्मात्मा धर्मगम्या धराधरा कपालीशा कलामूर्तिः कालाकलितविग्रहा सर्वशक्तिविनिर्मुक्ता सर्वशक्त्याश्रयाश्रया सर्वा सर्वेश्वरी सूक्ष्मा सूक्ष्मज्ञानस्वरूपिणी प्रधानपुरुषेशेषा महादेवैकसाक्षिणी सदाशिवाभियन्मूर्तिर्भेदमूर्तिरमूर्तिका एवं नाम्नां सहस्रेण स्तुत्वासौ हिमवान् गिरिः भूयः प्रणम्य भीतात्मा प्रोवाचेदं कृताञ्जलिः यदेतदैश्वरं रूपं घोरं ते परमेश्वरी भीतोऽस्मि साम्प्रतं दृष्ट्वा रूपमन्यत् प्रदर्शय एवमुक्ताथ सा देवी तेन शैलेन पार्वती संहृत्य दर्शयामास स्वं रूपमपरं पुनः नीलोत्पलदलप्रख्यं नीलोत्पलसुगन्धि च द्विनेत्रं द्विभुजं सौम्यं नीलालकविभूषितम् रक्तपादाम्बुजतलं सुरक्तकरपल्लवम् श्रीमद्विशालसंवृत्तं ललाटतिलकोज्ज्वलम् भूषितं चारुसर्वाङ्गं भूषणैरतिकोमलं दधानमुरसा मालां विशालां हेमनिर्मिताम् ईषत्स्मितं सुबिम्बोष्ठं नूपुरारावसंयुतं प्रसन्नवदनं दिव्यमनन्तमहिमास्पदम् तदीदृशं समालोक्य स्वरूपं शैलसत्तमः भीतिं सन्त्यज्य हृष्टात्मा बभाषे परमेश्वरीं हिमवान उवाच अद्य मे सफलं जन्म अद्य मे सफलं तपः यन्मे साक्षात् त्वमव्यक्ता प्रसन्ना दृष्टिगोचरा त्वया सृष्टं जगत्सर्वं प्रधानाद्यान् त्वयि स्थितं त्वय्येव लीयते देवि त्वमेव परमा गतिः वदन्ति केचित् त्वामेव प्रकृतिं प्रकृतेः पराम् अपरे परमार्थज्ञाः शिवेति शिवसंश्रयात् त्वयि प्रधानं पुरुषो महान् ब्रह्मा तथेश्वरः अविद्या नियतिर्माया कलाद्याः शतशो भवन् त्वं हि सा परमा शक्तिरनन्ता परमेष्ठिनी सर्वभेदविनिर्मुक्ता सर्वभेदाश्रयाश्रया त्वामधिष्ठाय योगेशि महादेवो महेश्वरः प्रधानाद्यं जगत्सर्वं करोति विकरोति च
त्वयैव संगतो देवः स्वात्मानन्दं समश्नुते त्वमेव परमानन्दस्त्वमेवानन्ददायिनी त्वमक्षरं परं व्योम महज्ज्योतिर्निरञ्जनं शिवं सर्वगतं सूक्ष्मं परं ब्रह्म सनातनं त्वं शक्रः सर्वदेवानां ब्रह्मा ब्रह्मविदामसि वायुर्बलवतां देवि योगिनां त्वं कुमारकः ऋषीणां च वसिष्ठस्त्वं व्यासो वेदविदामसि सांख्यानां कपिलो देवो रुद्राणामसि शङ्करः आदित्यानामुपेन्द्रस्त्वं वशूनां चैव पावकः वेदानां सामवेदस्त्वं गायत्री छन्दसामसि अध्यात्मविद्या विद्यानां गतीनां परमागतिः माया त्वं सर्वशक्तीनां कालः कलयतामसि ओङ्कारः सर्वगुह्याणां वर्णानां च द्विजोत्तमः आश्रमाणां गृहस्थस्त्वम् ईश्वराणां महेश्वरः पुंसां त्वमेकः पुरुषः सर्वभूतहृदि स्थितः सर्वोपनिषदां देवि गुह्योपनिषदुच्यसे ईशानश्चासि कल्पानां युगानां कृतमेव च आदित्यः सर्वमार्गाणां वाचां देवि सरस्वती त्वं लक्ष्मीश्चारुरूपाणां विष्णुर्माया विनामसि अरुन्धती सतीनां त्वं सुपर्णः पततामसि सूक्तानां पौरुषं सूक्तं सामज्येष्ठं च सामसु सावित्री चासि जाप्यानां यजुषां शतरुद्रियम् पर्वतानां महामेरुरनन्तो भोगिनामपि सर्वेषां त्वं परं ब्रह्म त्वन्मयं सर्वमेव हि रूपं तवाशेषविकारहीनम् अगोचरं निर्मलमेकरूपम् अनादिमध्यान्तमनन्तमाद्यं नमामि सत्यं तमसः परस्तात् यदेव पश्यन्ति जगत्प्रसूतिं वेदान्तविज्ञानविनिश्चितार्थाः आनन्दमात्रं प्रणवाभिधानं तदेव रूपं शरणं प्रपद्ये अशेषभूतान्तरसन्निविष्टं प्रधानपुंयोगवियोगहेतुं तेजोमयं जन्मविनाशहीनं प्राणाभिधानं प्रणतोऽस्मि रूपम् आद्यन्तहीनं जगदात्मरूपं विभिन्नसंस्थं प्रकृतेः परस्तात् कूटस्थमव्यक्तवपुस्तवैव नमामि रूपं पुरुषाभिधानम् सर्वाश्रयं सर्वजगद्विधानं सर्वत्रगं जन्मविनाशहेतुं सूक्ष्मं विचित्रं त्रिगुणं प्रधानं
नतोऽस्मि ते रूपमरूपभेदम् आद्यं महान्तं पुरुषाभिधानं प्रकृत्यवस्थं त्रिगुणात्मबीजम् ऐश्वर्यविज्ञानविरागधर्मैः समन्वितं देवि नतोऽस्मि रूपम् द्विसप्तलोकात्मकमम्बुसंस्थं विचित्रभेदं पुरुषैकनाथम् अनेकभेदैरधिवासितं ते नतोऽस्मि रूपं जगदण्डसंज्ञम् अशेषवेदात्मकमेकमाद्यं स्वतेजसा पूरितलोकभेदं त्रिकालहेतुं परमेष्ठिसंज्ञं नमामि रूपं रविमण्डलस्थम् सहस्रमूर्धानमनन्तशक्तिं सहस्रबाहुं पुरुषं पुराणं शयानमन्तः सलिले तवैव नारायणाख्यं प्रणतोऽस्मि रूपम् दंष्ट्राकरालं त्रिदशाभिवन्द्यं युगान्तकालानलकर्तृरूपम् अशेषभूताण्डविनाशहेतुं नमामि रूपं तव कालसंज्ञम् फणासहस्रेण विराजमानं भोगीन्द्रमुख्यैरपि पूज्यमानं जनार्दनारूढतनुप्रसुप्तं नतोऽस्मि रूपं तव शेषसंज्ञम् अव्याहतैश्वर्यमयुग्मनेत्रं ब्रह्मामृतानन्दरसज्ञमेकं युगान्तशेषं दिवि नृत्यमानं नतोऽस्मि रूपं तव रुद्रसंज्ञम् प्रहीणशोकं प्रविहीनरूपं सुरासुरैरर्चितपादपद्मं सुकोमलं देवि बिभासि शुभ्रं नमामि ते रूपमिदं भवानी। नमस्ते महादेवी नमस्ते परमेश्वरी नमो भगवती शानि शिवायै ते नमो नमः। त्वन्मयोऽहं त्वदाधारस्त्वमेव च गतिर्मम त्वामेव शरणं यास्ये प्रसीद परमेश्वरी। मया नास्ति समो लोके देवो वा दानवोऽपि वा जगन्मातैव मत्पुत्री सम्भूता तपसा यतः। एषा तवाम्बिके देवी किलाभूत् पितृकन्यका मेनाशेषजगन्मातुरहो मे पुण्यगौरवम्। पाहि माम् अमरेशानि मेनया सह सर्वदा नमामि तव पादाब्जं व्रजामि शरणं शिवाम्। अहो मे सुमहद्भाग्यं महादेवी समागमात् आज्ञापय महादेवी किं करिष्यामि शङ्करि। एतावदुक्त्वा वचनं तदा हिमगिरीश्वरः
सम्प्रेक्षमाणो गिरिजां प्राञ्जलिः पार्श्वगोऽभवत्। अथ सा तस्य वचनं निशम्य जगतोरणिः सस्मितं प्राह पितरं स्मृत्वा पशुपतिं पतिम्। देव्युवाच शृणुष्व चैतत्प्रथमं गुह्यमीश्वरगोचरम् उपदेशं गिरिश्रेष्ठ सेवितं ब्रह्मवादिभिः। यन्मे साक्षात् परं रूपमैश्वरं दृष्टमद्भुतं सर्वशक्तिसमायुक्तमनन्तं प्रेरकं परम्। शान्तः समाहितमना मानाहङ्कारवर्जितः तन्निष्ठस्तत्परो भूत्वा तदेव शरणं व्रज। भक्त्या त्वनन्यया तात मद्भावं परमाश्रितः सर्वयज्ञतपोदानैस्तदेवार्चय सर्वदा। तदेव मनसा पश्य तद्ध्यायस्व यजस्व तत् ममोपदेशात् संसारं नाशयामि तवानघ। अहं त्वां परया भक्त्या ऐश्वरं योगमास्थितं संसारसागरादस्मादुद्धराम्यचिरेण तु। ध्यानेन कर्मयोगेन भक्त्या ज्ञानेन चैव हि प्राप्याहं ते गिरिश्रेष्ठ नान्यथा कर्मकोटिभिः। श्रुतिस्मृत्युदितं सम्यक् कर्म वर्णाश्रमात्मकम् अध्यात्मज्ञानसहितं मुक्तये सततं कुरु। धर्मात् संजायते भक्तिर्भक्त्या सम्प्राप्यते परम् श्रुतिस्मृतिभ्यामुदितो धर्मो यज्ञादिको मतः। नान्यतो जायते धर्मो वेदाद्धर्मो हि निर्बभौ तस्मान्मुमुक्षुर्धर्मार्थी मद्रूपं वेदमाश्रयेत्। ममैवैषा पराशक्तिर्वेदसंज्ञा पुरातनी ऋग्यजुस्सामरूपेण सर्गादौ सम्प्रवर्तते। तेषामेव च गुप्त्यर्थं वेदानां भगवानजः ब्राह्मणादीन् ससर्जाथ स्वे स्वे कर्मण्ययोजयत्। येन कुर्वन्ति तद्धर्मं तदर्थं ब्रह्म निर्मितं तेषामधस्तान्नरकांस्तामिश्रादीन कल्पयत्। न च वेदादृते किञ्चित् शास्त्रं धर्माभिधायकं योऽन्यत्र रमते सोऽसौ न सम्भाष्यो द्विजातिभिः। यानि शास्त्राणि दृश्यन्ते लोकेऽस्मिन् विविधानि तु श्रुतिस्मृतिविरुद्धानि निष्ठा तेषां हि तामसी। कापालं भैरवं चैव यामलं वाममार्हतं कापिलं पाञ्चरात्रं च डामरं मोहनात्मकम्। एवं विधानि चान्यानि मोहनार्थानि तानि तु ये कुशास्त्राभियोगेन मोहयन्तीह मानवान्। मया सृष्टानि शास्त्राणि मोहायैषां भवान्तरे वेदार्थवित्तमैः कार्यम् यत्स्मृतं कर्म वैदिकम्।
तत्प्रयत्नेन कुर्वन्ति मत्प्रियास्ते हि ये नराः। वर्णानामनुकम्पार्थं मन्नियोगाद्विराट् स्वयं स्वायम्भुवो मनुर्धर्मान् मुनीनां पूर्वमुक्तवान्। श्रुत्वा चान्येऽपि मुनयस्तन्मुखाद्धर्ममुत्तमं चक्रुर्धर्मप्रतिष्ठार्थं धर्मशास्त्राणि चैव हि। तेषु चान्तर्हितेष्वेवं युगान्तेषु महर्षयः ब्रह्मणो वचनात्तानि करिष्यन्ति युगे युगे। 18 पुराणानि व्यासेन कथितानि तु नियोगाद् ब्रह्मणो राजन्स्तेषु धर्मः प्रतिष्ठितः। अन्यान्युपपुराणानि तच्छिष्यैः कथितानि तु युगे युगेऽत्र सर्वेषां कर्ता वै धर्मशास्त्रवित्। शिक्षाकल्पो व्याकरणं निरुक्तं छन्द एव च ज्योतिःशास्त्रं न्यायविद्या सर्वेषामुपबृंहणम्। एवं 14 तथा हि द्विजसत्तमाः चतुर्वेदैः सहोक्तानि धर्मो नान्यत्र विद्यते। एवं पैतामहं धर्मं मनुव्यासादयः परं स्थापयन्ति ममादेशाद् यावदाभूतसम्प्लवम्। ब्रह्मणा सह ते सर्वे सम्प्राप्ते प्रतिसञ्चरे परस्यान्तं कृतात्मानः प्रविशन्ति परं पदम्। तस्मात् सर्वप्रयत्नेन धर्मार्थं वेदमाश्रयेत् धर्मेण सहितं ज्ञानं परं ब्रह्म प्रकाशयेत्। ये तु संगान् परित्यज्य मामेव शरणं गताः उपासते सदा भक्त्या योगमैश्वरमास्थिताः। सर्वभूतदयावन्तः शान्ता दान्ता विमत्सराः अमानिनो बुद्धिमन्तस्तापसाः शंसितव्रताः। मच्चित्ता मद्गतप्राणा मज्ञानकथने रताः सन्न्यासिनो गृहस्थाश्च वनस्था ब्रह्मचारिणः। तेषां नित्याभियुक्तानां मायातत्त्वं समुत्थितं नाशयामि तमः कृत्स्नं ज्ञानदीपेन माचिरात्। ते सुनिर्धूततमसो ज्ञानेनैकेन मन्मयाः सदानन्दास्तु संसारे न जायन्ते पुनः पुनः। तस्मात् सर्वप्रकारेण मद्भक्तो मत्परायणः मामेवार्चय सर्वत्र मनसा शरणं गतः। अशक्तो यदि मे ध्यातुमैश्वरं रूपमव्ययम् ततो मे परमं रूपं कालाढ्यं शरणं व्रज। यद्यत् स्वरूपं मे तात मनसो गोचरं तव तन्निष्ठस्तत्परो भूत्वा तदर्चनपरो भव। यत्तु मे निष्कलं रूपं
चिन्मात्रं केवलं शिवं सर्वोपाधिविनिर्मुक्तमनन्तममृतं परम् ज्ञानेनैकेन तल्लभ्यं क्लेशेन परमं पदम् ज्ञानमेव प्रपश्यन्तो मामेव प्रविशन्ति ते तद्बुद्धयस्तदात्मानस्तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः मामनाश्रित्य परमं निर्वाणममलं पदं प्राप्यते न हि राजेन्द्र ततो मां शरणं व्रज एकत्वेन पृथक्त्वेन तथा चोभयथापि वा मामुपास्य महीपाल ततो यास्यसि तत्पदम् मामनाश्रित्य तत्तत्त्वं स्वभावविमलं शिवं ज्ञायते न हि राजेन्द्र ततो मां शरणं व्रज तस्मात्त्वमक्षरं रूपं नित्यं वा रूपमैश्वरम् आराधय प्रयत्नेन ततो बन्धं प्रहास्यसि कर्मणा मनसा वाचा शिवं सर्वत्र सर्वदा समाराधय भावेन ततो यास्यसि तत्पदम् न वै पश्यन्ति तत्तत्त्वं मोहिता मम मायया अनाद्यनन्तं परमं महेश्वरमजं शिवम् सर्वभूतात्मभूतस्थं सर्वाधारं निरञ्जनं नित्यानन्दं निराभासं निर्गुणं तमसः परम् अद्वैतमचलं ब्रह्म निष्कलं निष्प्रपञ्चकं स्वसंवेद्यमवेद्यं तत्परे व्योम्नि व्यवस्थितम् सूक्ष्मेण तमसा नित्यं वेष्टिता मम मायया संसारसागरे घोरे जायन्ते च पुनः पुनः भक्त्या त्वनन्यया राजन् सम्यग्ज्ञानेन चैव हि अन्वेष्टव्यं हि तद्ब्रह्म जन्मबन्ध निवृत्तये अहङ्कारं च मात्सर्यं कामं क्रोधं परिग्रहम् अधर्माभिनिवेशं च त्यक्त्वा वैराग्यमास्थितः सर्वभूतेषु चात्मानं सर्वभूतानि चात्मनि अवेक्ष्य चात्मनात्मानं ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा सर्वभूताभयप्रदः ऐश्वरीं परमां भक्तिं विन्देतानन्यभाविनीम् वीक्ष्यते तत्परं तत्त्वमैश्वरं ब्रह्मनिष्कलं सर्वसंसारनिर्मुक्तो ब्रह्मण्येवावतिष्ठते ब्रह्मणो हि प्रतिष्ठेयं परस्य परमः शिवः अनन्यश्चाव्ययश्चैकश्चात्माधारो महेश्वरः ज्ञानेन कर्मयोगेन भक्त्या योगेन वा नृप सर्वसंसारमुक्त्यर्थमीश्वरं शरणं व्रज एष गुह्योपदेशस्ते मया दत्तो गिरीश्वर
अन्वीक्ष्य चैतदखिलं यथेष्टं कर्तुमर्हसि। अहं वै याचिता देवैः सञ्जाता परमेश्वरात् विनिन्द्य दक्षं पितरं महेश्वर विनिन्दकम्। धर्मसंस्थापनार्थाय तवाराधनकारणात् मेनादेह समुत्पन्ना त्वामेव पितरं श्रिता। स त्वं नियोगाद्देवस्य ब्रह्मणः परमात्मनः प्रदास्यसे मां रुद्राय स्वयंवरसमागमे। तत्सम्बन्धान्तरे राजन् सर्वे देवाः सवासवाः त्वां नमस्यन्ति वै तात प्रसीदति च शङ्करः। तस्मात् सर्वप्रयत्नेन मां विद्धीश्वरगोचरां सम्पूज्य देवमीशानं शरण्यं शरणं व्रज। स एव मुक्तो हिमवान् देवदेव्या गिरीश्वरः प्रणम्य शिरसा देवीं प्राञ्जलिः पुनरब्रवीत्। विस्तरेण महेशानि योगं माहेश्वरं परं ज्ञानं चैवात्मनो योगं साधनानि प्रचक्ष्व मे। तस्यैतत्परमं ज्ञानमात्मनो योगमुत्तमं यथावद् व्याजहारेषा साधनानि च विस्तरात्। निशम्य बदनाम्भोजाद्गिरीन्द्रो लोकपूजितः लोकमातुः परं ज्ञानं योगासक्तोऽभवत् पुनः। प्रददौ च महेशाय पार्वतीं भाग्यगौरवात् नियोगाद् ब्रह्मणः साध्वीं देवानां चैव सन्निधौ। य इमं पठते ध्यायं देव्या माहात्म्यकीर्तनं शिवस्य सन्निधौ भक्त्या शुचिस्तद्भावभावितः। सर्वपापविनिर्मुक्तो दिव्ययोगसमन्वितः उल्लङ्घ्य ब्रह्मणो लोकं देव्याः स्थानमवाप्नुयात्। यश्चैतत् पठते स्तोत्रं ब्राह्मणानां समीपतः समाहितमनाः सोऽपि सर्वपापैः प्रमुच्यते। नाम्नामष्टसहस्रं तु देव्या यत्समुदीरितं ज्ञात्वार्कमण्डलगतामावाह्य परमेश्वरीम्। अभ्यर्च्य गन्धपुष्पाद्यैर्भक्तियोगसमन्वितः संस्मरन् परमं भावं देव्या माहेश्वरं परम्। अनन्यमानसो नित्यं जपेदामरणाद्विजः सोऽन्तकाले स्मृतिं लब्ध्वा परं ब्रह्माधिगच्छति। अथवा जायते विप्रो ब्राह्मणस्य शुचौ कुले पूर्वसंस्कारमाहात्म्याद् ब्रह्मविद्यामवाप्नुयात्। सम्प्राप्य योगं परमं दिव्यं तत्पारमेश्वरं शान्तः सुसंयतो भूत्वा शिवसायुज्यमाप्नुयात्। प्रत्येकं चाथ नामानि जुहुयात् सवनत्रयं महामारीकृतैर्दोषैर्
ग्रहदोषैश्च मुच्यते जपेद्वाहरहर्नित्यं संवत्सरमतन्द्रितः श्रीकामः पार्वतीं देवीं पूजयित्वा विधानतः सम्पूज्य पार्श्वतः शम्भुं त्रिनेत्रं भक्तिसंयुतः लभते महतीं लक्ष्मीं महादेव प्रसादतः तस्मात् सर्वप्रयत्नेन जप्तव्यं हि द्विजातिभिः सर्वपापापनोदार्थं देव्या नाम सहस्रकम्। सूत उवाच प्रसंगात् कथितं विप्रा देव्या माहात्म्यमुत्तमम् अतः परं प्रजासर्गं भृग्वादीनां निबोधत। इति श्रीकौर्मे महापुराणे पूर्वभागे देवी माहात्म्ये देव्या नाम सहस्रकथनं नाम 12ोऽध्यायः।